अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य गुवाहाटी नगरे एडवांटेज असम 2.0 इत्येतस्य निवेश इंफ्रास्ट्रक्चर समिट इत्येतस्य शिखर सम्मेलनस्य शुभारम्भं कुर्यात्। औद्योगिक विकास व्यापार सहभागिता एमएसएमई इति क्षेत्रेण सम्बद्धे कार्यक्रमे तत्र भवेत् बलम्। दिल्ली प्रदेशे भाजपा इति प्रशासनं सम्पूरयेत् स्वीयं पुनरपि एकं संकल्पं विधानसभायाः पटले समुपस्थापयिष्यन्ते। गतप्रशासनस्य कार्यक्रमम् अवलम्ब्य सीएजी इत्येतस्य लम्बितानि सर्वाणि अपि 14 प्रतिवेदनानि उपप्रवक्तुः नाम चयनमपि भवेत् अत्रान्तरे। संयुक्त राष्ट्र मानवाधिकार परिषदि विदेशमन्त्री डॉक्टर एस जयशंकरः वक्तव्यं प्रकाशितवान्। आतंकवाद सन्निभं रूपं न कथमपि सहिष्यते तावत् विदेशमन्त्रिणा बहुपक्षीय प्रणालेः आवश्यकतायामपि बलं प्रदत्तम्। दशसहस्रं हस्तनिर्मितेन अथ 550 विशिष्ट बसयान संचालनेन सह महाकुंभे अद्य जायेत निर्मितः कीर्तिस्तंभ विशेषः। श्वः महाशिवरात्रिपर्वानुषंगेण स्यात् महाकुंभ समापनम्। अपि च क्रीडावार्तायां चैंपियंस ट्रॉफी इत्येतस्यां क्रिकेट प्रतियोगितायां न्यूजीलैंड दलेन 5 स्तोभरक्षापुरस्सरं बांग्लादेश दलं पराजित्य भारतेन सह उपान्त्यचक्रे स्थानं सुनिश्चितम्। तावत् न्यूजीलैंड दलीय विजयेन सहैव पाकिस्तान दलं क्रिकेट प्रतियोगितायाः एतस्याः बहिर्भूतम्। इदानीं वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी असम यात्रारतः अस्ति। तत्र हि अद्य असौ ऐषमः एडवांटेज असम 2.0 इत्येतस्य निवेशावसंरचना शिखर सम्मेलनस्य शुभारम्भमपि कुर्यात्। अत्र उद्घाटनसत्रे 7 मन्त्रिस्तरीय सत्राणि अथ 14 विषयगतसत्राणि समाविष्टानि सन्ति। अत्र राज्यस्य आर्थिक परिदृश्य प्रदर्शिकाः व्यापक प्रदर्शिन्याः अपि प्रदर्शिताः भवेयुः। तावत् अत्र प्रदर्शिन्यां राज्यस्य औद्योगिक विकास वैश्विक व्यापार सहभागिता अथ तीव्रगत्या समेधमानम् उद्योग जगता सम्बद्धं प्रदर्शनं प्रदर्शितं भवेत्। अत्र प्रदर्शिन्यां 44,200 अपि अधिक प्रदर्शकाः सम्मिलिताः भवेयुः। एतस्मिन् शिखर सम्मेलने विभिन्नान्ताराष्ट्रिय संघटनानि, वैश्विक नेतारः, निवेशकाः, नीतिनिर्मातारः, उद्योग विशेषज्ञाः अथ छात्राः अपि सम्मिलिताः भवेयुः। तत्रैव प्रधानमंत्री नरेंद्र मोदी गतदिने गुवाहाटी नगरस्य सरुसजाई इति प्राङ्गणे चायोद्यानेन सम्बद्धानां जनजातीनां कार्यक्रमं झूमोइर् बिनन्दिनीन् प्राप्तवान्। कार्यक्रमे 8,000 जनजातीयाः प्रस्तुतिं प्रकाशितवन्तः। तावत् अद्भुत प्रदर्शनम् एतत् जनमनांसि रञ्जितवत्। प्रधानमंत्री नरेंद्र मोदी उक्तवान् यत् एषा पूर्वोत्तरराज्यस्य विविधतायाः समृद्ध प्रदर्शनी अस्ति। अत्र कार्यक्रमे विदेशमन्त्रिणा डॉक्टर एस जयशंकर इत्यनेन समं 60 देशानां प्रतिनिधयः राजदूताः अपि उपस्थिताः आसन्। अवधेयं यत् असमराज्यस्य सांस्कृतिक औद्योगिक विकासे चायोद्यानस्य महत्वपूर्णा भूमिका अस्ति। अत्र कार्यक्रमे प्रधानमंत्री नरेंद्र मोदी उक्तवान् यत् प्रवर्तमानं प्रशासनं चायोद्यानपराणां जनजातीनां विकासार्थं कार्यं समाचरति। भाजपा सरकार असम का विकास भी कर रही है और यहां के टी ट्राइब की सेवा भी कर रही है। हमारे इन परिवारों के अच्छे स्वास्थ्य के लिए असम सरकार चाय बागानों में 350 से ज्यादा आयुष्मान आरोग्य मंदिर भी खोल रही है। टी ट्राइब के बच्चों के लिए 100 से ज्यादा
मॉडल टी गार्डन स्कूल भी खोले जा गए। स्वरोजगार के लिए 25,000 रुपये की सहायता दे रही है। तत्रैव सरुज्जाय इति प्राङ्गणे गमनावधौ जनाः प्रधानमन्त्रिणः भव्यम् अभिनन्दनं कृतवन्तः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः बिहार, मध्यप्रदेश, गुजरात इति राज्यत्रयस्य यात्राम् उद्दिश्य गता अस्ति। तावत् राष्ट्रपतिः अद्य बिहारराज्ये पटना मेडिकल कॉलेज इत्येतस्मिन् शताब्दी समारोहे सहभागितां समाचरेत्। तत्रैव श्वः अर्थात् फेब्रुवरी मासस्य 26 दिनाङ्के राष्ट्रपतिपदासीना द्रौपदी मुर्मुः मध्यप्रदेशस्य छतरपुरस्थे गढास्थले श्री बागेश्वर जनसेवा समिति द्वारा आयोज्यमाने सामूहिक विवाह समारोहे सम्मिलिता भविष्यति। अत्रान्तरे असौ स्टैच्यू ऑफ यूनिटी इति प्रतिमायां श्रद्धाञ्जलिमपि अर्पयिष्यति। अथ गुजरातराज्यस्य केवडियास्थले आयोजयिष्यमाणायां नर्मदारत्यामपि सम्मिलिता भविष्यति। ततः परं राष्ट्रपतिवर्या फेब्रुवरी मासस्य 27 दिनाङ्के केवडियास्थले एकता कौशल विकास केन्द्रमुपेत्य तत्र अहमदाबाद नगरे राष्ट्रिय डिजाइन इति संस्थानस्य 44तमे दीक्षान्तसमारोहे उपस्थिता भविष्यति। फेब्रुवरी मासस्य 28 दिनाङ्के राष्ट्रपतिः गान्धीनगरे राष्ट्रिय फॉरेन्सिक इति विज्ञान विश्वविद्यालयस्य तृतीये दीक्षान्तसमारोहे सहभागितां समाचरेत्। एतदतिरिच्य असौ भुजस्थले स्मृतिवन भूकंप स्मारकमपि गमिष्यति। निजयात्रायाः अन्ते तावत् राष्ट्रपतिवर्या मार्च मासस्य आद्ये दिनाङ्के यूनेस्को इति विश्वरिक्थस्थलस्य धोलावीरा इत्येतस्य यात्रां कुर्यात्। वस्तुतः प्रधानमन्त्री नरेन्द्र मोदी ह्यः त्रयाणां राज्यानां प्रवासं विहितवान्। असौ क्रमशः मध्यप्रदेशं, बिहारराज्यम्, असमराज्यं च गतवान्। असौ प्रथमतः मध्यप्रदेशस्य राजधान्यां भोपालनगरे ग्लोबल इन्वेस्टर्स समिट इत्येतत् सम्मेलनम् उद्घाटितवान्। ततः बिहारराज्यस्य भागलपुरे प्रधानमन्त्री कृषकयोजनायाः 19-क्रमिकं देयराशिं लाभार्थिभ्यः प्रापितवान्। ह्यः सायं च प्रधानमन्त्री असमराज्यस्य गुवाहाट्यां पारम्परिकनृत्यसन्ध्यादिषु कार्यक्रमेषु अपि सहभागितां विहितवान्। दिल्ली प्रदेशे अद्य भाजपा इत्येतत् दलीयं प्रशासनं सम्पूरयेत् पुनरपि एकं सङ्कल्पं सम्पूरयितुं तत्र सिद्धमस्ति। विधानसभायाः पटले गतप्रशासनस्य कार्यजातम् अवलम्ब्य CAG इत्येतस्य लम्बितानि सर्वाणि अपि 14 प्रतिवेदनानि समुपस्थितानि भवेयुः। अथ दिल्ल्याः विधानसभायाः उपप्रवक्तुः अपि नामचयनम् अत्रान्तरे जायेत। विदेशमन्त्री डॉक्टर एस जयशंकरः उक्तवान् यत् भारतदेशेन मानवाधिकाराणां संरक्षणार्थं सदैव सक्रिया भूमिका निर्व्यूढा अस्ति। डॉक्टर जयशंकरः जिनेवा इत्यत्र प्रवर्तमानं संयुक्तराष्ट्र मानवाधिकारपरिषदः 58तमं सत्रं दृश्य-श्रव्य-परान्तर्जालमाध्यमेन सम्बोधितवान्। असौ उक्तवान् यत् भारतीया दृष्टिः स्वसहायकानां प्राथमिकतानुरूपक्षमतानां निर्माणम् अथ मानवसंसाधनानाम् आधारभूतसंरचनाक्रमस्य दृढीकरणम् अस्ति। सः एतदपि उक्तवान् यत् भारतं सर्वदैव आतङ्कवादं विरुध्य अस्ति, एतद्विनाशाय दृढतया कार्याचरणं करोति इति। एतेन सममेव डॉक्टर एस जयशंकरः उक्तवान् यत् भारतेन आर्थिकविकासक्षेत्रे अपि उल्लेखनीया प्रगतिः कृता अस्ति। लक्षशः जनाः दैन्यावस्थाः बहिः आनीताः सन्ति। दिल्ली विधानसभायां गतदिने विधायकाः स्वपदस्य शपथवचनं विभिन्नासु भाषासु स्वीकृतवन्तः। तेषु संस्कृतभाषायां 9 संख्याकाः विधायकाः शपथग्रहणं कृतवन्तः। संस्कृतशपथकर्तारः कर्तृषु विधेयकेषु कपिलमिश्रः, तत्र राजेन्द्रसिंह यादवः, कुमार महावरः, संजीव झाः च सम्मिलिताः सन्ति। अवलोकयन्तु तावत् दिल्ल्याः प्रसिद्धनेतुः कपिलमिश्रस्य विधायकत्वेन शपथग्रहणम्। भारतस्य संविधानस्य सत्यां श्रद्धां स्थानं च दास्ये।
तथा यत्तदनुमित्तं अहं प्रतिष्ठाशी तस्य कर्तव्यानि यथापूर्वं निर्वक्ष्यामि। अहं कपिल मिश्रा विधानसभायाः सदस्यत्वेन निर्वाचितः निश्चयेन परमेश्वरस्य नाम्ना शपथं विधिना स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठां च धारयिष्ये यथं भारतस्य सम्पूर्ण प्रभुत्व सम्पन्नताम् अखण्डतां च रक्षयिष्यामि तथा यत् पदं धरितुम् अहम् उद्यतः अस्मि तस्य कर्तव्यानि श्रद्धापूर्वकं निर्वक्ष्यामि। साम्प्रतं काशी तमिल संगमम् इत्यनेन कार्यक्रमेण सम्बद्धा वार्ता। काशी तमिल संगमम् इत्याख्यं विशिष्टं समायोजनं ह्यः सम्पन्नम् अभवत्। समायोजनेन एतस्मिन् भारतीय विविधतायाम् एकतायाः निदर्शनं सततम् अवाप्तम्। वस्तुतः 10 दिवसीये काशी तमिल संगमे अनेके सांस्कृतिक कार्यक्रमाः आयोजिताः, यन्माध्यमेन प्रतिपदं भारतीय संस्कृतिगतम् ऐक्यं समक्षमायातम्। तावत् वाल्मीकि कम्ब रामायणगतां समानतामाधृत्य तत्र विशेष संगीत प्रस्तुतिः अपि सञ्जाता। परंपरा और संस्कृति में भारत भूमि की तुलना सिर्फ भारत भूमि की से ही की जा सकती है। 141 वर्षों में एक बार होने वाले इस दिव्य कुंभ मेले में काशी तमिल संगमम एक होकर काशी और तमिलनाडु के बीच के प्राचीन सांस्कृतिक संबंध को सुंदर रूप से प्रकट करता है। दर्शनात् प्रसदसि जननात् कमलालये काश्यां तु मरणान्मुक्तिः काश्यां तु मरणान्मुक्तिः स्मरणा अरुणाचले திருவாரூர்ல பிறந்தால் முக்தி காசியில இறந்தால் முக்தி। काशी तमिल संगमम स्थले वाराणस्याम् अस्मदीय सहयोगिना डॉक्टर नारायण दत्त मिश्रेण संगीत प्रस्तोत्र्या सिन्धुजया सह एतेन सम्बद्धा एव संवादः साधितः। तावत् वार्ता अत्र सम्बद्धा वार्ता अत्रैव अवसानतां याति। तत्र एतेन सम्बद्धमेव तत्र वार्ता संस्करणं प्रस्तोतुम् अग्रे सन्तु भवन्तः सन्नद्धाः। भारतीय संस्कृत्यां वस्तुतः विविधताः दरीदृश्यन्ते। तत्र विविधतासु कथमिव एकतायाः निदर्शनं जायते तस्यैव उपस्थापनम् अत्र वाराणस्याः नमो घट्टे तावत् प्रदर्श्यमानमस्ति। अस्माकं तत्र सान्निध्यं भजते तत्र सिन्धुजा या तमिल संगीत व्याख्यानकर्त्री अस्ति। असौ कम्बरामायणादिकम् अथ वाल्मीकि रामायणादिकं तत्र विषयम् अङ्गीकृत्य प्रस्तौति यत् कथमिव समानता नाम ग्रन्थद्वये वर्तते इति। तावत् महोदय कृपया विज्ञापयतु यत् किं तत्र साम्यमस्ति इति। जहाँ वाल्मीकि रामायण से श्री राम को एक मर्यादा पुरुषोत्तम के रूप से प्रस्तुत किया गया है, वही कम्ब रामायण से श्री राम को भगवान साक्षात महाविष्णु के रूप अवतार के रूप से प्रस्तुत किया गया है। द कम्ब रामायण इज वेरी ब्यूटिफुली पोर्ट्रेड एज विथ इट्स द पोएटिक एफिशिएंसी। श्री राम और सीता के प्रेम, रावण की पतन, हनुमान जी की भक्ति और so much of poetic beauty are enriched in Kamba Ramayana. And the Uvamanam we say in Tamil, that Darshanik Samriddhi is abundant in Kamba Ramayana. I am very happy to be participating in Kashi Tamil Sangamam as a part of Government of India's initiative, and I presented Kamba Ramayanam's beauty in Hindi with Kamba Ramayana songs and Ramcharitmanas songs.
तर्हि एषा आसीत् तत्र तमिळ्सङ्गीतव्याख्यानकर्त्री सिन्धुजा, या सर्वं तत्र तथ्यजातं तत्र विशदितवती यत् कथमिव कम्बरामायणस्य अथवा वाल्मीकिरामायणस्य मध्ये सम्बन्धविशेषः अस्ति इति, यद्द्वारा वस्तुतः भारतीयसंस्कृतेः विविधतायाम् अपि सत्यां तत्र एकतायाः तत्त्वं निदर्शितं जायते। अहं तावत् दृश्याङ्ककाभ्यां सुनीलललिताभ्यां सह नारायणदत्तमिश्रः, वाराणसीतः, DD न्यूज़।